लक्ष्मीकान्तं कमलनयनं योगिध्यानगम्यां वन्दे विष्णु भवार्यं सर्वलोकैकनाथम्। ॐ कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे परमौतिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिं गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि। ॐ लक्ष्मीनारायणाभ्यां नमः। लक्ष्मीनारायण सरस्वती देवी नमः। अब खुला पार्टीहरू गाडीको अगाडिपट्टि राखेको मैले त्यो तल ठिक छ, त्यो लिएर हात जोडी एकछिन ध्यान गर्नु। ओम गणपतये नमः। म नाम मन्त्र भन्छु, अलिक यसो सम्झेर। हरि ओम गणपतये नमः, सूर्याय नमः, दिव्याय नमः, शिवाय नमः, विष्णवे नमः, विनायकाय नमः, दुर्गाय नमः, वायुवे नमः, आकाशाय नमः, शुक्राय नमः, सूर्यपिङ्गलाभ्यां नमः। नवग्रह देवताहरूको यसो ध्यान गर्ने। ओम सूर्यपिङ्गलाभ्यां नमः, ओम सोममङ्गलाभ्यां नमः, ओम भौराभ्यां नमः, बुधधान्याभ्यां नमः, शुक्रसिद्धाभ्यां नमः, शनिकाभ्यां नमः, राहुशनिकाभ्यां नमः, केतुग्रहाभ्यां नमः, बुधाय नमः, ईश्वराय नमः, स्कन्दाय नमः, हरे नमः, ब्राह्मणे नमः, हेमाय नमः, कालाय नमः, चित्रगुप्ताय नमः, अग्नये नमः, अभ्यो नमः, भूमे नमः, विष्णवे नमः, इन्द्राय नमः, हिमाय नमः, नृते नमः, वरुणाय नमः, वायवे नमः, सोमाय नमः, ईशानाय नमः, प्रणताभ्यां नमः। ओम ध्रुवाष्टपशिवे नमः, धातुजाते नमः, वीरभद्रकाय गौर्याय सरस्वती सत्यवे नमः, विनायकाय नमः, ब्राह्मणे नमः, विष्णवे नमः, रुद्राय नमः, अर्काय नमः, बृहस्पतये नमः, कुलदेवाय नमः, स्थानदेवाय नमः, ईश्वरको नाम वास्तविक सार्वभौम ओम ब्रह्मा मुरारी भानु शशि सर्वे देव नमः। धूपम् आग्रहयामि, दीपं दर्शयामि। के अरे ओम त्वपरासागरोत्पन्नं कृष्णकृतकरे निर्मिता सर्वदेवातो पावमानाय धीमहि तन्नो शङ्खः प्रचोदयात्। संकटदेवताभ्यो नमः। हरि ओम हरि ओम ब्राह्मण।